ఓం శ్రీ మహాలక్ష్మ్యై నమః. శ్రీ మహాలక్ష్మీదేవి కవచం. ఈ లక్ష్మీదేవి కవచాన్ని బ్రహ్మపురాణం నుండి తీసుకోబడింది. ఈ కవచం లోకరక్షణ కోసం నిర్మించబడింది. ఈ కవచం పారాయణం చేయటం వలన కేవలం భౌతికమైన సంపదే కాకుండా సమగ్రమైనటువంటి జీవిత విజయాన్ని, రక్షణను, సంతానాన్ని, అంతిమ మోక్షాన్ని కూడా ప్రసాదించగలదని ఫలశ్రుతి. అంతటి మహిమాన్వితమైనటువంటి ఈ కవచాన్ని భక్తితో పారాయణ చేద్దాం. అస్య శ్రీ మహాలక్ష్మీ కవచమంత్రస్య బ్రహ్మా ఋషిః గాయత్రీ ఛందః మహాలక్ష్మిర్దేవతా శ్రీ మహాలక్ష్మీ ప్రీత్యర్థం జపే వినియోగః. ఇంద్ర ఉవాచ సమస్తకవచానాం తు తేజస్వి కవచోత్తమం ఆత్మరక్షణమారోగ్యం సత్యం త్వం బ్రూహి గీష్పతే. శ్రీగురురువాచ మహాలక్ష్మ్యాస్తు కవచం ప్రవక్ష్యామి సమాసతః చతుర్దశసు లోకేషు రహస్యం బ్రహ్మణోదితం. బ్రహ్మోవాచ శిరో మే విష్ణుపత్నీ చ లలాటమమృతోద్భవ చక్షుషీ సువిశాలాక్షి శ్రవణే సాగరాంబుజ. ఘ్రాణం పాతు వరారోహ జిహ్వా మామ్నాయ రూపిణీ ముఖం పాతు మహాలక్ష్మీః కంఠం వైకుంఠవాసిని. స్కంధౌ మే జానకీ పాతు భుజౌ భార్గవనందిని బాహుద్వౌ ద్రవిణీ పాత్ కరౌ హరివరాంగనా. వక్షః పాతు చ శ్రీర్దేవి హృదయం హరిసుందరీ కుక్షిం చ వైష్ణవీ పాత్ నాభిం భువనమాతృకా. కటిం చ పాతు వారాహి శక్తినీ దేవదేవతా ఊరు నారాయణీ పాతు జానునీ చంద్రసోదరీ. ఇందిరా పాతు జంఘే మే పాదౌ భక్తనమస్కృతా నఖాన్ తేజస్వినీ పాత్ సర్వాంగం కరుణామయీ. బ్రహ్మణా లోకరక్షార్థం నిర్మితం కవచం శ్రియః యే పఠంతి మహాత్మానస్తే చ ధన్యా జగత్రయే. కవచేనావృతాంగానాం జనానాం జయదా సదా మాతేవ సర్వసుఖదా భవత్వ మమరేశ్వరీ. భూయః సిద్ధిమవాప్నోతి పూర్వోక్తం బ్రహ్మణా స్వయం లక్ష్మీర్హరిప్రియా పద్మా ఏతన్నామత్రయం స్మరన్ నామత్రయమిదం జప్త్వా స యాతి పరమాం శ్రియం. యః పఠేత్ స చ ధర్మాత్మా సర్వాన్ కామానవాప్నుయాత్. అస్య శ్రీ మహాలక్ష్మీ కవచమంత్రస్య బ్రహ్మా ఋషిః గాయత్రీ ఛందః మహాలక్ష్మిర్దేవతా శ్రీ మహాలక్ష్మీ ప్రీత్యర్థం జపే వినియోగః. ఇంద్ర ఉవాచ సమస్తకవచానాం తు తేజస్వి కవచోత్తమం ఆత్మరక్షణమారోగ్యం సత్యం త్వం బ్రూహి గీష్పతే. శ్రీగురురువాచ మహాలక్ష్మ్యాస్తు కవచం ప్రవక్ష్యామి సమాసతః చతుర్దశసు లోకేషు రహస్యం బ్రహ్మణోదితం. బ్రహ్మోవాచ శిరో మే విష్ణుపత్నీ చ లలాటమమృతోద్భవ చక్షుషీ సువిశాలాక్షి శ్రవణే సాగరాంబుజ. ఘ్రాణం పాతు వరారోహ
जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पात् करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पात् नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पात् सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्व ममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात् अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः इन्द्र उवाच समस्तकवचानां तु तेजस्वि कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुज घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पात् करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पात् नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पात् सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्व ममरेश्वरी भूयः सिद्धिमवाप्नोति
पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात्। अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुज घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पात् करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पात् नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान् तेजस्विनी पात् सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्वममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात्। अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुज घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः
कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पात् करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पात् नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पात् सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्व ममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात् अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः इन्द्र उवाच समस्तकवचानां तु तेजस्वि कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुज घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पात् करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पात् नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पात् सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्व ममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा
एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात्। अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वि कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितम्। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुज घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पातु सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्व ममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात्। अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वि कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितम्। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुज घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः
कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पात् करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पात् नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पात् सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्व ममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात् अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः इन्द्र उवाच समस्तकवचानां तु तेजस्वि कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुज घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पात् करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पात् नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पात् सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्व ममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं
नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात्। अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वि कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितम्। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुज घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पात् करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पात् नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान् तेजस्विनी पात् सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्वमरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात्। अस्य श्रीमहालक्ष्मीकवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता श्रीमहालक्ष्मीप्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तु तेजस्वि कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीष्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः 14 लोकेषु रहस्यं ब्रह्मणोदितम्। ब्रह्मोवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषी सुविशालाक्षी श्रवणे सागराम्बुज घ्राणं पातु वरारोहा जिह्वा माम्नायरूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु
भुजौ भार्गवनन्दिनी बाहुद्वौ द्रविणी पात् करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पात् नाभिं भुवनमातृका कटिं च पातु वाराही सक्थिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इन्दिरा पातु जङ्घे मे पादौ भक्तनमस्कृता नखान्तेजस्विनी पात् सर्वाङ्गं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियः ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गानां जनानां जयदा सदा मातेव सर्वसुखदा भवत्व ममरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामानवाप्नुयात् इति श्रीब्रह्मपुराणे श्रीमहालक्ष्मीकवचं सम्पूर्णम्।